नमोऽस्तु देवि वाराही जयैकारस्वरूपिणी। जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जयक्रोडास्तु वाराही देवि त्वाञ्च नमाम्यहं। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानं वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिनि ते नमः। रन्धे रन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्योस्तम्भकरी वन्दे त्वां जिह्वास्तम्भकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरु ते योग्नौ वाचात्मिके नमः। ठचतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फड्रूपेण जय आध्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। नमस्तुभ्यं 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 नमो नमः। इदमाद्याननस्तोत्रं सर्वपापविनाशनं। पठेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रुवो नाशं दुःखरोगपमृत्यवाः। महादायुष्यमाप्नोति आलक्ष्मीर्नाशमाप्नुयात्।